హాయ్ శరత్ సాయి. ఇవాళ M2 టెస్ట్ ఉంది అంతేనా? మాడ్యూల్ 2. మాడ్యూల్ పేరేంటి? శ్రద్ధ మాడ్యూల్. చాప్టర్స్ ఏమేమి ఉన్నాయి? 17, 14, 1. 3 chapters. ఓకే, 14th అధ్యాయం గుణత్రయ విభాగం. 17th చాప్టర్ పేరేంటి? 7 Sattvatraya Vibhaga Yoga. శ్రద్ధాత్రయ విభాగ యుగం. ఫస్ట్ చాప్టర్ పేరు? Arjuna Visada Yoga. 3 చాప్టర్స్. నేను ఎక్కడి నుంచి స్టార్ట్ చేయమంటే అక్కడ స్టార్ట్ చేయాలి. ఓకే. ఫస్ట్ గుణత్రయ విభాగం యోగం అడుగుతాను, తర్వాత 17లోకి వెళ్దాం, తర్వాత 1లోకి వెళ్దాం. సత్వం Okay. రజస్తమ ఇతి. Sattvam Rajastama iti. Guno Prakriti Sambhavaha. Nepananti Mahabaho. Dehe Dehina Madvayam. Tatra స్ట్రైట్ గా Sattvam చూడు నా ఇంకా. Nirmala. ఉమ్. Ente? అలానే చూడు స్ట్రైట్ గా నా ఇంకా. గో హెడ్. Tatra Sattvam Nirmalatvat. प्रकाशकमनामयं युगसङ्ख्येन बध्नाति ज्ञानसङ्ख्येन ज्ञानग रजो रागात्मकं विद्धि कृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गसिद्धेयं जैनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालसनिद्राभिः तन्निबध्नाति भारत तत्त्वं सुखे सञ्जयति तजःकर्मणि भारत ज्ञानमाहुतात्तमः प्रमादे सञ्जयत्युत లోభ ప్రవృత్తిరారంభ. लोभ प्रवृत्तिरारम्भः कर्मणा वशमस्पृहा तदस्येतानि जायन्ते दृढे परतस्य वा अप्रकाशो प्रवृत्तिस्य प्रमादमोह एव च तमस्येतानि जायन्ते विवृते पुरनन्दन यदा सत्त्वे प्रवृत्तेतु न प्रलयं याति देहभृत् सर्वतमविदं लोकान् अमलान् प्रतिपद्यते तदस्ति तत्त्वात् संजायते ज्ञानं. तत्त्वा सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोह तमसः ఎదురుగా చూడు. ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जगन्याज्ञानवृत्तिस्ताः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृश्यात् पश्यति गुणेभ्यश्च परं वेति मद्वारं सोऽधि गच्छति गुणानेतानतीत्यति देहि देहसमुद्भवान् जन्म मृत्युञ्जरा दुःखैः मुक्तमुदमश्नुते अर्जुन उवाच कैस्त्रीन् गुणानेतान् अटितो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानि वर्तते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च मानव तत्त्वेऽस्ति संवृत्तानि न निवृत्तानि काङ्क्षति मानापमानयोस्तुल्यः मानापमानयोस्तुल्यः तुल्यो मित्रादिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते त्वां चयोप्यभिचारेण भक्तियोगेन सेवते सगुणान् समधीतेतान् ब्रह्मभूयाय कल्पते ब्रह्मणो प्रतिष्ठाहं तस्यापि सदा शाश्वतस्य धर्मस्य सुखस्य काण्डि यस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रय भाग योगो नाम षोडशोऽध्यायः. 17th అధ్యాయం స్టార్ట్ చేయి. అథ సప్తదశోధ్యాయ. ओके, सप्तदशोऽध्यायः तदात्रय भाग योगः. अर्जुन उवाच ये शास्त्रात् विधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का प्रश्ना सत्त्वमहोरजस्तमः. श्रीभगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी सेवा तामसी चेति तान् शृणु आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपः तथा दानं तेषां भेदमेवं शृणु आयुष्यत्वबलारोग्य सुखप्रीतिविवर्धनाः दास्यास्मि गस्तिरा हृद्याः आहारा सात्विकः प्रियाः कट्वं ललवनात्युष्ण तीक्ष्णरूक्ष्णविदायिनः आहारा राजसस्यस्ताः दुःखशोकामयाप्रद यातयामं घटरसं भूतिपर्युषितं च यत् उच्चिष्टमपि चामेद्यं भोजनं तामसप्रियम्. देवद्विजगुरु प्राज्ञा पूजनं शौचमार्जवं ब्रह्मचार्यमहिंसत शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियतं चेत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादसंयत्वं मौनमात्मविनिग्रहः वा संशुद्धिरित्येतत् तपो मनस उच्यते श्रद्धया परया तत्सदिति निर्देशः.
ఓం తత్సదితి నిర్దేశः బ్రహ్మణస్తే విరస్ఫుటः బ్రహ్మణాస్తే న వేదాస్త ఇత్యక్ష విహితः పురా తస్మాదోమిత్యుదాహృత్య యజ్ఞదాన తపక్రియాः ప్రవర్తంతే విధానోక్తాः సర్వం బ్రహ్మమాడినాం తదిత్యనభిసంధాయ परमेज्ञ तपक्रियाः दानक्रिया च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च तदित्ये तपयुज्यते प्रसन्ते कर्मणि तदा सत्यब्दापार చిన్నగా युज्यते చిన్నగా చిన్నగా మరి పదాలు దొరికిపోతున్నాయి మెల్లగా यज्ञे చెప్పు. तपसि दाने च इति ఉమ్. सदिति चोच्यते कर्म चैव तदर्थीयं परित्यवाभिधीयते अश्रद्धया कृतं दत्तं तपस्तप्तं कृतं चेत् असंद्युच्यते पादन च तप्रेत्यनु इह ओम दत्सरिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे शताद्रविभागयोगो नाम सप्तदशोऽध्यायः ఓకే. అత్ర శూరా మహేశ్వాసాः अटसूरा महेश्वासा भीमाजो समायुरी ईरानो विराटस्य दुकुलस्य महारथः दृष्टकेतुश्चिकितानः काशीराजश्च वीर्यवान् कुलचित्कुण्डिभोजश्च देव्यस्य नरपुङ्गवः विरामन्यश्च అయనేషు చ సర్వేషు अयनेषु सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु చూడు. सर्व एव हि तस्य सञ्जनयन् हास्यं कुरुवृद्धो पितामहः सिंहनादविनद्योचाहि शङ्खं दत्त्वा प्रतापवान् तदा शङ्कश्च చిన్నగా भैर्यश्च చిన్నగా చెప్పు. तदा शङ्कश्च भैर्यश्च पनवानकगोमुखाः सह ఇలా చెప్పు. सैवाभ्यहस्यन्त शब्दस्तु मूलोऽभवत् तस्मै तैर्हयेयुक्ते आटस्य दिने स्थितौ माधवः पाण्डवसेवा दिव्यशङ्खौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दत्त्वा ద్రుపదో ద్రౌపదేయాశ్చ द्रुपदो द्रौपदेयाश्च सर्वस्तौपुटिविपदे सौभद्रश्च महाबाहुः शङ्कान्तत्म पृथक् प्रकृत् ततसौ सुधातराष्ट्राणां हृदयानि व्यधारयत् नामस्य पुटिवीं चैवाटुं लव्येन नादयन् अनव्यवस्थितान् दृष्ट्वा धातराष्ट्रान् तपित्वचः प्रवृत्ते शस्त्रसंवादे अनुरुद्धम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमः महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये स्थापयित्वा रथं स्थापय मेच्युता यावदेतान्तरिक्षेऽहं योद्धुकामनवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् समुद्यमे योत्स्यमानः न वेक्षेऽहं न्यायेते च समागतः శశురాన్ సుహృదశ్చైవ असुरां सुकृतस्यैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया पर्याविष्टः विषीदन्निनमब्रवीत् अर्जुन उवाच दुष्प्रेमं सुहृदं कृच्छ्रुं समुपस्थितं क्षीरन्ति मम गात्राणि मुखं च परिशुष्यति वैपदृश्यशरीरे मे रोमहर्षस्तजायते ఆచార్య పితరః పుత్రాः आचार्य पितुः पुत्राः हृदयैव च पितामहः मातुलः पौत्राः शालासम्बन्धिनस्ततः एतान् हन्तुमिच्छामि नतोऽपि मधुसूदन కులక్షయే ప్రణశ్యంతి कुलक्षये प्रणश्यन्ति कुलजन्माः शाश्वताः कुलजन्मा सनातनाः धर्मिणस्ते कुलं कृष्णम् अतन्मोऽपि भवत्युत अतन्मोऽपि भवात् कृष्ण परिशन्ति कुलस्त्रियः तेषु दुष्टासु वासनया जयदेवन्न शङ्करः शङ्करो नरकायैव कुलज्ञानां कुलस्य च మెల్లగా చెప్పు మెల్లగా. कुलज्ञानां कुलस्य च नतन्ति पितरो येषां मृत्तपिण्डोदकक्रियाः दोषैरैतैः कुलज्ञानां वर्णसङ्करकारकैः उच्चार्यन्ते जातधर्माः कुलधर्माश्च शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो पटमत्पापम् कर्तुं व्यवस्थिता वयं यद्राज्यसुखलोभेन हन्तुं शोषणमुद्यते यदि मां प्रतीकारम् अस्तं शस्त्रपाणयः दातराष्ट्रान्निहन्युः तन्मेक्षेमतरं भवेत् सञ्जय उवाच एवं मुक्त्वा अर्जुनसङ्ख्ये ततोपस्थोपाविशत् विसृज्य सचरं चापं शोकसंविघ्नमानसः ॐ दत्सरिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः వెరీ గుడ్. మెమరైజేషన్ సూపర్. ప్రొనౌన్సియేషన్ కూడా బాగుంది. కొంచెం మెల్లగా చెప్పు, ఎంజాయ్ చేస్తూ. ఎదుటి వాళ్ళకి నీకంటే వచ్చు కాబట్టి గబగబా ఉంటుంది, బట్ వినే వాళ్ళకి కొంచెం శ్రావ్యంగా ఉంటే చాలా బాగుంటుంది. బట్ ఎక్స్ట్రాడినరీ మెమరైజేషన్ చక్కగా చేసావు. ప్రొనౌన్సియేషన్ కూడా చాలా చాలా బాగుంది.
వెరీ గుడ్. ఓకే, Thank you, uncle. M2 అయిపోయింది. నెక్స్ట్ M3యా? కర్మ M3, మార్చుడు. 3, వెరీ 4, గుడ్, 5, 6. వెరీ గుడ్. బ్రహ్మాండంగా చేస్తావు, చక్కగా చేయి. వెరీ గుడ్ జాబ్ నాన్న, ప్రౌడ్ ఆఫ్ యూ. బాయ్. Thank you, uncle. Thank you. ठीक है Sir, थैंक यू सर bye, థ్యాంక్ యూ. sir. బాయ్.